तामीहोपहवये श्रियं मनसः कामं आकोतिं वाच सत्यमसीमहि वासूनां रूपम् अन्नशमयि श्रीः सजतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दमः श्रियं वासज मे कुले मातरं पद्ममालिनीं मायापसृजन्तु स्निग्धानि चकलितापशमे गृहे नीच देवीं मातरं श्रियं वासज मे कुले आरोद्रं पुष्करणीं पुष्टिं पिङ्गलं पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमयावः आरोद्रं यः करणीं यष्टिं सुवर्णं हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमयावः आरोद्रं यः करणीं यष्टिं सुवर्णं हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमयावः तङ्म आवह जातवेदो लक्ष्मीम् अनपगामिनीं मायस्यां हिरण्यं प्रभूतं गावो दास्यो स्वानविन्धेयं कुरुकानहं यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्महं सूक्तं पञ्चदशदशं च श्रीकामः सततं जपेत् श्रीयै नमः।